ॐ आरक्तेन शरीरेण रक्तान्तातललोचनः महाभोगकृताटोप शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्र शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे। सुश्वेतेन तु देहेन श्वेते तूलापलशेखरः चारुभोगकृताटोपो हारचारुविभूषणः वासुकिर्नाम नागेन्द्रो रुद्रपूजापरो महान् महापापविषं हत्वा शान्तिमाशु करोतु मे। अतिपीतेन देहेन स्फुरद्भोगदसम्पदा तेजसा चातिदीप्तेन कृतस्वस्ति कलाञ्छनः नागरात्तक्षकश्रीमान् नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषविषावहः। अतिकृष्णेन वर्णेन स्फुटो मटकमस्तकः कण्ठे रेखा तपोपेता घोरदंष्ट्रायुधोद्यतः कर्कोटको महानागो विषदर्पाबलान्वितः विषशस्त्राग्निसन्तापं हत्वा शान्तिं करोतु मे। पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुरकृताभासो ग्रीवायां शुभलक्षणः ख्यातपद्मो महानागो हरपादार्चने रतः करोतु मे महाशान्तिं महापापं विषक्षयम्। पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचिरैर्भूषितो मूर्ध्नि सर्वदा।